परमात्मने नमः अथ सप्तमो अध्यायः ज्ञानविज्ञानयोगः। श्रीभगवानुवाच, मय्यासक्तमनाः पार्थ योगैर्युञ्जन्मदाश्रय असंशयं समग्रं माम् यथा ज्ञास्यसि तच्छृणु। ज्ञानन्तेऽहं सविज्ञानम् इदौ वक्ष्याम्य शेषतः यज्ञात्वानेह भूयोऽन्यत् ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये, यथा तामपि सिद्धानां कश्चिन्मा वेत्ति तत्त्वतः। भूमिरापो नलो वायुः खं मनो बुद्धिरेव च। अहङ्कार इतीयं मे भिन्ना प्रकृतिरष्ठदा। अपरेयमितस्त्वान्यं प्रकृतिर्विद्धि मे परां। जीवभूतां महाबाहो ययेदं दार्यते जगत्। एतद्योनीनि भूतानि सर्वाण्युपदारय। अहं कृष्णस्य जगतः प्रभवः प्रलयस्तथा। मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। सॉरी। रस्योऽहमप्सु कौन्तेय प्रभास्मि शशिसु योः। प्रणवः सर्ववेदेषु शब्दखे पौरुषं ऋषु। पुण्यो गन्धः पृथिव् व्याज्ञ तेजश्चास्मि विभावसौ। जीवनं सर्वभूतेषु तपश्चास्मि तपस्विचो। बीजं मा सॉरी बीजं मां सर्वभूतानां विद्धि पार्थ सनातनम्। बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस् विनामहं। बलं बलवतां चाहं कामरागविवर्जितं। धर्मो विरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विक भावाः राजास्था मस्साश्चये। मत्थ एवेति तान् विद्धि नत्वहन्तेषु ते मयि। त्रिभिर्गुणो गुणमयैर्वा वैः सर्वमिदं जगत्। मोहितन्नाभिजानाति मामेभ्यः परमव्ययम्। देवि हेष्या गुणमयी मम माया दुराध्यया। मामेव ये प्रपद्यन्ते माया मेथा अन्तरन्ति ते। नामान् दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमाः। मायया पहृतज्ञानाः आसुरं भावमाश्रिताः। चतुर्विधा भजन्ते मां जना सुकृतिं नोर्जुन। आर्तो जिज्ञा सुरर्थार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते। प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः। उदारा सर्व एवैते ज्ञानीत्वात्मैव मे मतम्।
आस्तितः स हि युक्तात्मा मामेवानुत्तमां गतिं बहूनां जन्मनामन्ते नानावान् मां प्रपद्यते वसुदेवः सर्वमिति समहात्मा सुदुर्लभः कामैस्तैस्तैर्हृतज्ञानाः प्रपद्यन्तेऽन्यदेवताः तन्तन्नियममास्थाय प्रकृत्या नियतास्वया यो यो यायान् तानुं भक्तः श्रद्धायार्चितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विदधाम्यहं सतया श्रद्धया युक्तः स्तस्य राधा नमीहते लभते च ततः कामान् मयैव विहितान् हितान् अन्तवन्तु पलन्तेषां तद्भवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तव्यक्तिमापन्नं मन्यन्ते माम बुद्धयः परं भावमजानन्तः मामाव्ययमनुत्तमं नाहं प्रकाशं सर्वस्य योगा माया समावृतः मूढो यन्नाभिजानाति लोको मामजमव्ययं वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मान्तु वेद न कश्चन इच्छा द्वेष समस्तेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तपः येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोह निर्मुक्ताः भजन्ते मां दृढाव्रताः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विद्धु कृत्स्नं आध्यात्मं कर्म चाखिलं साधिभूतादि दैवं मां साधियुज्ञा च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्ते चेतसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः सर्वधर्मान् परित्यज्य मामेकं शरणौ व्रज अहं त्वां सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः सर्वं कृष्णार्पणमस्तु।